संसदः सदनद्वये महत्वपूर्णानि विधायि कार्याणि सूचीबद्धानि। लोकसभायाम् ऊर्जा संरक्षण संशोधन विधेयकं 22-द्विसहस्रतमं प्रस्तोष्यते। तत्रैव राज्यसभायां राष्ट्रिय डोपिंग रोधी विधेयकं 22-द्विसहस्रतमं विचारार्थं पटले प्रस्तोष्यते। राज्यसभायां ह्यः महार्घता विषये चर्चा। विपक्षस्य प्रश्नाः वित्तमन्त्रिणा उत्तरिताः। कथितं यत् प्रशासनेन भारतीयाधिकोषेण च मुद्रास्फीतौ 6% अपचित्यर्थं पादक्षेपानि उत्थापितानि। वस्तुसेवाकर विषये विपक्षस्य आरोपान् निरस्तीकृत्वा महार्घतायां राजनीतिकरणे आलोचितः। प्रतिगृहं त्रिवर्णध्वजाभियानान्तर्गते लालकिले इति क्षेत्रात् संसदपर्यन्तं द्विचक्रिकयानेषु त्रिवर्णध्वजयात्रायाः आयोजनम्। उपराष्ट्रपतिः एम वेंकैया नायडू हरितपताकां दर्शयित्वा यात्रामिमां प्रारप्स्यते। अमेरिकी सदनस्य नेतुः नान्सी पेलोसी इत्यस्य ताइवान यात्रामालक्ष्य अमेरिका चीन देशयोर्मध्ये कर्षणे वृद्धिः। ताइवानदेशं प्राप्य नान्सी पेलोसी वर्यया सह अद्य ताइवानदेशस्य राष्ट्रपतिः संवदिष्यति। पेलोसी अकथयत् यत् ताइवानदेशेन सह सम्बन्धाः दृढीभविष्यन्ति। शिष्टमण्डलस्य यात्रेयं लोकतन्त्रस्य समर्थनाय अमेरिकायाः प्रतिबद्धतायाः प्रतीकभूतः। राष्ट्रमण्डल स्पर्धानां पञ्चमे दिवसे भारतेन लॉन बॉल तथा टेबल टेनिस स्पर्धयोः स्वर्णपदकं विजितं। तत्रैव भारतोत्तोलन बैडमिण्टन स्पर्धयोः रजतपदकं प्राप्तम्। पञ्चमदिवसपर्यन्तं भारतीयैः क्रीडकैः 13 पदकानि विजितानि। 20-20 स्पर्धायाः तृतीये द्वन्द्वे सूर्यकुमार पंतयोः उत्कृष्टप्रदर्शनेन भारतेन वेस्ट इण्डीज दलं 7 सुरक्षास्तोभेन पराजितम्। अनेन विजयेन सह भारतीयं दलं श्रृङ्खलायाम् अग्रत्वं भजते। अभिवादये, अहमस्मि सत्यप्रिया। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ वार्ताः। ऊर्जामन्त्री आर.के. सिंहः अद्य लोकसभायाम् ऊर्जा संरक्षण संशोधन विधेयकं 20-22 प्रस्तोष्यते। अस्य विधेयकस्य उद्देश्यः नवीकरणीय ऊर्जायाः संवर्धनं, कार्बनोत्सर्जनस्य न्यूनीकरणं च अस्ति। संशोधनेन ऊर्जा संरक्षण नीतौ परिवर्तनं भविष्यति। अपि च शिक्षामन्त्री धर्मेन्द्र प्रधानः केन्द्रीय विश्वविद्यालयीय नीतौ संशोधनाय विधेयकमपि सदने चर्चाय प्रस्तोष्यति। तथैव 93+100 इत्यनेन नियमेन सह भारते क्रीडा संवर्धनाय गृहीतानां पदक्षेपानां विषये अपि चर्चा भविष्यति। राज्यसभायां डोपिंग रोधी विधेयकं 20-22, फैमिली कोर्ट्स संशोधन विधेयकं 20-22 चर्चानन्तरं पारितो भविष्यतः। विधेयके 2 लोकसभायां पारिते जाते। वित्तमन्त्रिणा निर्मला सीतारमणेन कथितं यत् भारतीया अर्थव्यवस्था नैकैः देशैः सह विकसित अर्थव्यवस्थानाम् अपेक्षया निश्चितरूपेण सुचारुस्थितौ वर्तते। देशे आवश्यकवस्तूनां मूल्यवृद्धिविषये राज्यसभायाम् उत्तरं प्रदानेन सह सीतारमणेन कथितं यत् देशस्य बृहद् आर्थिकमूलतत्त्वानि दृढानि सन्ति। वित्तमन्त्रिणा सूचितं यत् महार्घता 7% अस्ति। प्रशासनेन भारतीयाधिकोषेण च मुद्रास्फीतौ 6% अपचित्यर्थं पादक्षेपानि उत्थापितानि। देशः स्वातन्त्र्यस्य अमृतमहोत्सवम् आमानयते। प्रधानमन्त्रिणा नरेन्द्रमोदिना देशवासिनः बोधिताः यत् ते प्रतिगृहं त्रिवर्णाभियाने भागं गृह्णन्तु। स्वातन्त्र्यस्य अमृतमहोत्सवस्य अन्तर्गते सर्वेषु प्रदेशेषु अस्मिन् मासे 13तः 15 दिनाङ्कं पर्यन्तं स्वगृहेषु त्रिवर्णध्वजोत्तोलनं भविष्यति। देशस्य विभिन्नेषु क्षेत्रेषु त्रिवर्णध्वजयात्रा प्रचलति। अस्यां यात्रायां स्थानीयजनाः, प्राशासनिकविभागश्च सम्मिलिताः सन्ति। अस्यां श्रृङ्खलायाम् एव अद्य संसदः सदस्या अपि द्विचक्रिकयानेषु त्रिवर्णध्वजयात्राम् आयोक्ष्यन्ते। यात्रामिमाम् उपराष्ट्रपतिः एम वेंकैया नायडू हरितपताकां दर्शयित्वा प्रारप्स्यति।
तेन सह केन्द्रीय संस्कृतिपर्यटनमन्त्री जी किशन रेड्डी अपि उपस्थितो भविष्यति। तिरङ्गायात्रा लालकिला इति दुर्गात् प्रारभ्य विजय चौक इति स्थले समाप्ता भविष्यति। भारतीयाधिकोषस्य 2023-2024 वित्तीयवर्षस्य कृते मौद्रिकनीतिसमितेः उपवेशनमद्य प्रारप्स्यते। उपवेशनमिदम् अगस्तमासस्य 5 दिनाङ्कपर्यन्तम् अर्थात् सप्ताहस्य अन्तिमकार्यदिवसपर्यन्तं प्रचलिष्यति। भारतीयाधिकोषः शुक्रवासरे उपवेशनानन्तरं मौद्रिकनीतेः घोषणां करिष्यति। मौद्रिकनीतिसमितेः उपवेशने पुनरेकवारं रेपो रेट् इत्यस्य कृते निर्णयः सम्भाव्यते। विदेशमन्त्री डॉक्टर एस जयशंकरः अद्यारभ्य कम्बोडिया देशस्य यात्रां विधास्यति। अस्मिन् यात्रावधौ सः नोम्पेन् नगरे आयोजिते आसियान् भारतयोः मन्त्रिस्तरीये वार्षिकसम्मेलने सहभागं गृहीष्यति। आसियान् संघटनस्य सदस्यदेशानां भारतस्य च मध्ये सहभागस्य समीक्षा अपि भविष्यति। भारत-मालदीव-देशयोर्मध्ये द्विपक्षीय सहयोगं वर्धितुं 6 सन्धिपत्राणि हस्ताक्षरितानि। एतेषु 400 सामाजिकावासघटकानां निर्माणं, अन्तर्जालीय सुरक्षा, मत्स्यक्षेत्रे पूर्वानुमानक्षमता, आपदा प्रबन्धनम् इत्यादयः विषयाः सम्मिलिताः सन्ति। द्वयोर्देशयोर्मध्ये प्रतिनिधिमण्डलस्य वार्ता विहिता, यस्यां मिथः सहयोगे प्रगतिसमीक्षा कृता। प्रधानमन्त्रिणा नरेन्द्रमोदिना कथितं यत् भारत-मालदीव-देशयोर्मध्ये निकटसम्पर्कः, समन्वयञ्च महत्त्वपूर्णम् अस्ति। प्रधानमन्त्री नरेन्द्र मोदी सूचितवान् यत् अस्माभिः ग्रेटर माले इति क्षेत्रे सामाजिकावासघटकानां निर्माणपरियोजनायाः निरीक्षणं विहितम्। एतदतिरिच्य तेन 200 सामाजिकावासघटकेभ्यः अपि अतिरिक्तं वित्तीयं साहाय्यं घोषितम्। आज राष्ट्रपति सोली के साथ मैंने कई विषयों पर व्यापक चर्चा की। हमने हमारे द्विपक्षीय सहयोग के सभी आयामों का आकलन किया और महत्वपूर्ण क्षेत्रीय एवं वैश्विक मुद्दों पर भी विचारों का आदान प्रदान किया। अभी कुछ देर पहले हमने ग्रेटर माला कनेक्टिविटी प्रोजेक्ट की शुरुआत का स्वागत किया। यह मालदीव का सबसे बड़ा इंफ्रास्ट्रक्चर प्रोजेक्ट होगा। हमने आज ग्रेटर माले में 4000 सोशल हाउसिंग यूनिट्स उसके निर्माण के प्रोजेक्ट का रिव्यू भी किया। मुझे ये घोषणा करते हुए प्रसन्नता है कि हम इसके अतिरिक्त 2000 सोशल हाउसिंग यूनिट्स के लिए भी फाइनेंशियल सपोर्ट देंगे। प्रधानमन्त्री मोदी अकथयत् यत् भारतस्य साहाय्येन मालदीवदेशे प्रचलितानां परियोजनानां यथासमयं पूर्तये भारतदेशः $100 मिलियन मित्यात्मकम् अतिरिक्तवित्तीय साहाय्यं प्रदास्यति। आज राष्ट्रपति सोली के साथ मैंने कई विषयों पर व्यापक चर्चा की। हमने हमारे द्विपक्षीय सहयोग के सभी आयामों का आकलन किया और महत्वपूर्ण क्षेत्रीय एवं वैश्विक मुद्दों पर भी विचारों का आदान प्रदान किया। अभी कुछ देर पहले हमने ग्रेटर माला कनेक्टिविटी प्रोजेक्ट की शुरुआत का स्वागत किया। यह मालदीव का सबसे बड़ा इंफ्रास्ट्रक्चर प्रोजेक्ट होगा। हमने आज ग्रेटर माले में 4000 सोशल हाउसिंग यूनिट्स उसके निर्माण के प्रोजेक्ट का रिव्यू भी किया। मुझे ये घोषणा करते हुए प्रसन्नता है कि हम इसके अतिरिक्त 2000 सोशल हाउसिंग यूनिट्स के लिए भी फाइनेंशियल सपोर्ट देंगे। आतंकवादमपकर्तुं प्रतिबद्धतां प्रकटयता मालदीवस्य राष्ट्रपतिना कथितं यत् अस्य सर्वे प्रारूपाः निरस्तीकरणीयाः। राष्ट्रपतिना इब्राहिम मोहम्मद सोलिह वर्येण मालदीवस्य अनारतसहयोगाय भारतं प्रति कार्तज्ञं प्रकटितम्। Prime Minister and I discussed the issue of terrorism
We both reiterated a firm commitment to the work against terrorism in all its forms and manifestations, and strengthen cooperation to enhance maritime safety and security in the Indian Ocean region. देशे कोरोना सूच्यौषधिप्रयोगे सततं वृद्धिः परिलक्ष्यते। कोरोनाविभीषिकां विरुद्धं प्रभावपूर्णोपायरूपेण प्रारब्धे अस्मिन् सूच्यौषधि अभियानान्तर्गते देशे अधुना यावत् 82.4-200-कोटितोप्यधिकाः सूच्यौषधयः प्रयुक्ताः सन्ति। सूच्यौषधि अभियानस्य 64-500तमे दिवसे 39 सूच्यौषधयः प्रयुक्ताः सन्ति। सूच्यौषधि अभियानमिदं देशे कोरोना विभीषिकातः जनानां सुरक्षायाः एकः महत्वपूर्णोपायः अथ च अस्य अनारतम् उच्चस्तरीया समीक्षा निरीक्षणञ्च विधीयते। हिमाचलप्रदेशस्य चम्बा क्षेत्रे महद्वृष्ट्यनन्तरं भूस्खलनम् अभवत्। चम्बायां भूस्खलनस्य आश्चर्यमयं मिश्रितं चलचित्रं प्राप्तम्। सततं वृष्ट्यानन्तरं कोटिपुल इति क्षेत्रस्य समीपस्थे शैले अपदलनं प्रारब्धम्। भूस्खलनस्य घटनानन्तरं तत्रस्थाः पर्यटकाः आक्रान्ताः जाताः। मार्गेषु पतितानां शैलखण्डानां कारणेन वाहनानां गतयः न्यूनतां प्राप्ताः। सूचनाप्राप्त्यनन्तरं स्थलं प्राप्तस्य लोकनिर्माणविभागस्य यन्त्राणि जनाश्च मार्गमुद्घाटयितुं तत्पराः आसन्। भारतीय तटरक्षकबलेन केरलस्य त्रिशूरे समुद्रे निमग्नाः 5 धीवराः परित्राताः। सङ्कटसन्देशप्राप्त्यानन्तरं तटरक्षकदलेन यथासमयं जवीयेन नौकायाः अन्वेषणं कृतम्। नौकायाम् आरूढाः सर्वे जनाः सुरक्षितरूपेण निष्कासिताः सन्ति। अमेरिकी सदनस्य नेता नैन्सी पेलोसी ताइवान यात्रायाम् अस्ति। अद्य प्रातः ताइवानदेशस्य संसदः उपाध्यक्षेण सह ताइवानदेशस्य संसदि पेलोसी ताइवानदेशस्य समर्थनं सबलं प्रतिपादितवती। तया कथितं यत् अमेरिकादेशेन कर्षणवृद्धस्य कारणभूतं कार्यं न विधीयते। तया ताइवानदेशः विश्वस्य स्वतन्त्रतमेषु समाजेषु एकः उद्घोषितः। ताइवान प्राप्तायाः अमेरिकी प्रतिनिधिसभायाः वक्तुः नैन्सी पेलोसी वर्यायाः ताइवानस्य विदेशमन्त्रिणा स्वागतं विहितम्। नैन्सी पेलोसी वर्यायाः ताइवान यात्रामालक्ष्य चीनदेशेन रोषः प्रकटितः। अस्मिन् प्रकरणे विरोधं प्रदर्शयता चीनदेशेन अमेरिकादेशस्य राजदूतः निकोलस बर्न्स संवादाय आहूतः। नैन्सी पेलोसी ट्वीटमाध्यमेन कथितवती यत् अस्माकं प्रतिनिधिमण्डलस्य ताइवान यात्रा ताइवानदेशस्य जीवन्त लोकतन्त्रस्य समर्थनाय अमेरिकादेशस्य प्रतिबद्धतायाः प्रतीकभूतः अस्ति। ताइवानदेशस्य नेतृत्वेन सह अस्माकं चर्चा अस्माकं सहभागित्वं प्रतिपादयति। राष्ट्रमण्डलस्पर्धानां 5मे दिवसे क्रीडितासु स्पर्धासु भारतेन 13 पदकानि विजितानि, येषु 5 स्वर्णपदकानि, 5 रजतपदकानि तथा 3 कांस्यपदकानि च सन्ति। लॉन बॉल इत्यस्यां स्पर्धायां भारतीय महिलादलेन ऐतिहासिकं स्वर्णपदकं प्राप्तम्। दलेन तेन दक्षिणाफ्रिकादलम् अन्तिमे चक्रे पराजितम्। तत्रैव टेबल टेनिस स्पर्धायां पुरुषदलेन स्वर्णपदकं विजितम्। मंगलवासरे क्रीडितायां भारोत्तोलन स्पर्धायां विकास ठाकुरेण रजतपदकं प्राप्तम्। भारतीय बैडमिण्टन दलेनापि रजतपदकं विजितम्। 20-प्रतिविंशति स्पर्धायाः मंगलवासरे क्रीडिते तृतीये द्वन्द्वे सूर्यकुमारपन्तयोः उत्कृष्टप्रदर्शनेन भारतेन वेस्ट इण्डीज दलं 7 सुरक्षास्थोबेन पराजितम्। अनेन विजयेन सह भारतीयं दलं श्रृङ्खलायाम् अग्रत्वं भजते। एतत् वार्तासंस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।